Bana görsün. My name is Peknika. My mother name is Madhavi. My father name is Kishore. My sister name is Mautika. ఈ రోజు నేను సిక్స్త్ చాప్టర్ చెప్పబోతున్నాను. ఓం శ్రీ పరమాత్మనే నమః. అత షష్ఠోధ్యాయ ఆత్మ సంయమ యోగ. శ్రీ భగవాను వాచ అనాశిత కర్మ ఫలం కార్యం కర్మ కరోత్యః సన్యాసీ చ యోగి చ నర నిర్విఘ్న చాక్రియః యం సన్యాసి ఇతి ప్రాహుః యోగంతం విద్ధి పాండవ తస్యోన్యస్త సంకల్పః యోగి భవతి కశ్చన ఆరుక్షర్మనిర్యోగం కర్మకారణముచ్యతే యోగారూఢస్య తచ్చైవ సమకారణముచ్యతే యదా హినేంద్రియాతేషు న కర్మస్వ న స్వజ్యతే సర్వసంకల్ప సన్యాసి యోగారూఢ చ దోచతే గూఢరేదాత్మనాత్మానం నాత్మానమవసాదయేత్ ఆత్మైవ ఆత్మనో బంధుః ఆత్మైవ సి ప్రాత్మనః बन्धुरात्मात्मनस्तस्य येनात्मेनात्मनाजितः अनात्मनश्च शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तश्च परमात्मा समाहितः शीतोष्णदुःखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतुक्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टात्मकाञ्चनः शून्मिथ्यानुदासीनः मध्यस्थन्वेषबन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानः सीदितः एकाकीयत चित्तात्मा निराशीर परिग्रह तुझो देशे प्रतिष्ठाप्य शिरमासनमात्मनः नास्त्युचितं नास्ति नीचं शैलाजिनकोत्तरं तत्र कारणं मनः कृष्ण यत् चित्तेन्द्रियक्रियः उपविश्यासने युञ्जात् योगमात्मा विशुद्धये समं कायशिरो ग्रीवं धारयन्नचलं शिरः सम्प्रेक्ष्य राशिराग्रं तं दिशश्चनवलोकयन् प्रशान्तमनः प्रशान्त प्रशांतात्मा विगतभिः ब्रह्मचारी व्रते स्थिरः मनः संयम्यमच्चित्तः युक्तासीत मत्परः युञ्जन्नेवं तदात्मानं योगिनीतमानसः शान्तनिर्वाणपरमां मत्तं तावति गच्छति नात्यस्नतस्य योगोऽस्ति न चैकाग्नं मनस्नतः न चाधिस्वप्नशीलश्च दैगतो नैव च अर्जुन युक्ताहारविहारश्च युक्तचेतस्य कर्मसु युक्तस्वप्नावबोधश्च योगो भवति दुःखः यदा नियतं चित्तम् आत्मन्येवावतिष्ठति सर्वकामेभ्यः युक्त इत्युच्यते तथा यथा दीपो निवातः स मेघदेशोपमास्पृतः योगिनो यत् चित्तस्य युञ्जनो योगमात्मना यत्तो परमते चित्तुं निरूढं योगसेवा यत्र चैवात्मनात्मानं पश्यन्नात्मनो तुष्यति सुखमात्यन्तिकं यत्तत् बुद्धिग्राहमतीन्द्रियं वेत्ति यत्तं सेवायां दर्शयति तत्त्वतः यं लब्ध्वाचापरं लाभं मन्यतेनाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्येत् तं विद्या दुःखसंयोगं वियोगं योगसन्निधं तनिश्चयेन योक्तव्यः योगो निर्भिन्न चेतसा संकल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषितः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः शनैः परमे बुद्ध्यागृतिर्विहितया आत्मसंस्थं मनः कृष्ण न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियम्येत ततो आत्मन्येवावशन्येत् प्रशान्तमनसं हीनं योगिनं सुखमुत्तमम् उपादिशान्तरजसं ब्रह्मभूतमकल्मषं युञ्जन्नेवं तदात्मानं योगिनीतमानसः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमुत्तमं सर्वभूतस्थिकं व्योमं वदत्ये तत्त्वमासिता सर्वथा वर्तमानोऽपि स योगी मय वर्तते Already आत्मोप were jumping, Nana. First of all, Yunjan Sadatmanam, say again correctly. नित्यमेवं तदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थिकं व्योमं भजते Sarvabhuta भूतानि चात्मनि इच्छते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्य अहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थिकं यो मां भजते तत्त्वमासिता सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मोपमेन सर्वत्र समं पश्यति अर्जुन वायति वा दुःखं स योगी परमो मतः अर्जुन उवाच योगं योगत्वया प्रोक्तः साम्येन मधुसूदन एतत् यो मां योऽयं योगत्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलं हि चिन्तितं चञ्चलं हि मनः कृष्ण प्रमादबलवर्धनं तस्याहं निग्रहं मन्ये वार्विदसु दुष्करं श्रीभगवानुवाच असंशयं महाबाहो मनोदुग्गिग्रहं जलम् अभ्यासेन च कौन्तेय वैराग्येण च गृह्यति असयतात्मना योगः दुष्पाप इति मे मतिः पश्चात्मना तु यतता यत्नो वाप्तुमुपायता
अर्जुन उवाच अयति श्रद्धयोपेतः योगाचलितमानसः अप्राप्य योगसंसिद्धिं काङ्क्षिं कृष्ण गच्छति कच्चिन्नो विभ्रष्टः छिन्नाभ्रं नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्म नश्यति एतन्मे संचेत् कृष्ण चेतुर्मनश्च चेतितः तदन्येषं चेष्याश्च चेतानपद्यते श्रीभगवानुवाच पार्थ नैवेतमामुच्य विनाशस्तस्य विद्यते तै कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यतुकां लोकां जित्वा शाश्वती समाः शुचिन्नो श्रीमतां गेहे योगः भ्रष्टोऽपि जायते अथवा योगिनामेव कुले भवति धीमता एतद्धि दुर्लभतरं लोके जन्मनु कीदृशं तत्ततं बुद्धिसंयोगं लभते पौरुतेहितं तथेति ततो भूयः संसिद्धो गुरुनन्दन पूर्वाभ्यासेन तेनैव हन्यते शोभितः जिज्ञासुरपि योगस्य शब्दब्रह्मादि वर्तते प्रयत्नाभिमानस्तु योगी संशुद्ध किल्बिषः अनेक जन्म संसिद्धिं ततो याति पराङ्गतिं तपस्व्योधिको योगी ज्ञानिज्ञोऽपि मतोऽधिकः कर्मेभ्यश्चाधिको योगी तस्माद् योगी भवार्जुन योगिनां सर्वे च मद्गतेनान्तरात्मनं श्रद्धावान् वदते यो मन् समयुक्ततमो मतः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम सप्तमोऽध्यायः। What is the chapter number? Atma Samyama Yoga Nama. षष्ठोऽध्यायः। Okay. There are mistakes. Shakyo, Dani, Shakno, chapter now. There are some mistakes. It's fine. Okay. Jai Gurudatta. Just